महेश्वरो नाट्यशास्त्रं प्रवक्ष्यामि ब्रह्मणा यदुदाहुतं देवतानां शिरस्तस्तु गुरूणामास्य संस्थिता वक्षस्तश्चैव विप्राणां शेषे त्वनियमो भवेत् विष्णुशक्तिसमुत्पन्ने चित्रवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोऽस्तुते समुद्रवसने देवी पर्वतस्थनमण्डले नाट्यं करिष्ये भूदेवी पादघातं क्षमस्व मे कटी कर्णसमायत्रा कूर्परां सशिरस्तथा समुन्नत उरश्चैव सौष्ठवं नाम तद्भवेत् प्रायेण करणे कार्यो वामो वक्षस्थितः करो चरणश्चानुगश्चापि दक्षिणस्तु भवेत्करः अर्धचन्द्रोऽप्यरालश्च सुखतुण्डस्तथैव च मुष्टिश्च शिखराख्यश्च कपिर्धः कटकामुखः शोचास्य पद्मकोशश्च तथा वै सर्पशीर्षकः मृगशीर्षः परो ज्ञेयो हस्ताभिनययोतृभिः काङ्गूलश्चलपद्मश्च चतुरो भ्रमरस्तथा हंसास्यो हंसपक्षश्च संदंसो मुकुलस्तथा ऊर्णनाभः ताम्रचूडः चतुर्विंशादिमेकरः कर्कटः स्वस्तिकस्तथा दोलाहस्तः पुष्पपुटः उत्सुङ्गशिवलिङ्गकः कटकावर्धनश्चैव कर्तरी स्वस्तिकस्तथा शकटः शङ्खचक्रौ च सम्पुटः पाशकीलकौ मत्स्यकूर्मवराहश्च गरुडो नागबन्धकः खट्वाभेरुण्डाख्यश्च अवहितस्तथैव च 24 संख्याकाः संयुताः कथिताः कराः తర్వాత हितं स आलोलितं धुतं कंपितं च परावृत्तम् उक्षिप्तं परिवाहितं नवधा कथितं शीर्षं नाट्यशास्त्रविशारदैः తర్వాత నవరసాల శ్లోకం శృంగారహాస్య కరుణా రౌద్రవీరభయానకః భీభత్సాద్భుతశాంతశ్చ నవనాట్యే రసాస్మృతాః సమం చైవ अंचितः कुंचितः ఇంతటితో 6 శ్లోకాలు కంప్లీట్ అయ్యాయి.